श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे त्रयोदशोत्तरशततमः सर्गः। रावणपत्नीविलापः। रावणं निहतं श्रुत्वा राघवेण महात्मना अन्तःपुराद्विनिष्पेतुः राक्षस्यः शोककर्षिताः। वार्यमाणाः सुबहुशः वेष्टन्त्यः क्षितिपांशुषु विमुक्तकेश्यः दुःखार्ताः गावो वत्सहता इव। उत्तरेण विनिष्क्रम्य द्वारेण सह राक्षसैः प्रविश्यायोधनं घोरं विचिन्वन्तो हतं पतिम्। राजपुत्रेति वादिन्यः हा नाथेति च सर्वशः परिपेतुः कबन्धाङ्कां महीं शोणितकर्दमाम्। ता बाष्पपरिपूर्णाक्ष्यः भर्तृशोकपराजिताः करेण्वैव नर्दन्त्यः विनेदुर्हतयूथपाः। ददृशुस्तं महावीर्यं महाकायं महाद्युतिं रावणं निहतं भूमौ नीलाञ्जनचयोपमम्। ताः पतिं सहसा दृष्ट्वा शयानं रणपांशुषु निपेतुस्तस्य गात्रेषु छिन्ना वनलता इव। बहुमानात् परिष्वज्य काचिदेनं रुरोदः चरणौ काचिदालिङ्ग्य काचित्कण्ठेऽवलम्ब्य च। उद्धृत्य च भुजौ काचित् भूमौ स्म परिवर्तते हतस्य वदनं दृष्ट्वा काचिन्मोहम् उपागमत्। काचिदङ्के शिरः कृत्वा रुरोदमुखमीक्षति स्नापयन्ती मुखं बाष्पैः तुषारैरिव पङ्कजम्। एवमार्ताः पतिं दृष्ट्वा रावणं निहतं भुवि चुक्रुशुर्बहुधा शोकात् भूयस्ताः पर्यदेवयन्। येन वित्रासितः शक्रः येन वित्रासितो यमः येन वैश्रवणो राजा पुष्पकेण वियोजितः। गन्धर्वाणां ऋषीणां च सुराणां च महात्मनां भयं येन महद्दत्तं सोऽयं सेते रणे हतः। असुरेभ्यः सुरेभ्यो वा पन्नगेभ्योऽपि वा तथा न भयं यो विजानाति तस्येदं मानुषाद्भयम्। अवध्यो देवतानां यः तथा दानवरक्षसां हतः सोऽयं रणे सेते मानुषेण पदातिना। यो न शक्यः सुरैर्हन्तुं न यक्षैर्नासुरैस्तथा सोऽयं कश्चिदिवा सत्त्वः मृत्युं मर्त्येन लम्भितः। एवं वदन्त्यो बहुधा रुरुदुः तस्य ताः स्त्रियः भूय एव च दुःखार्ताः विलेपुश्च पुनः पुनः।
अशृण्वता च सुहृदां सततं हितवादिनां मरणायाहृता सीता घातिताश्च निशाचराः एताः सममिदानीं ते वयम् आत्म च पातिताः ब्रुवाणोऽपि हितं वाक्यम् इष्टो भ्राता विभीषणः धृष्टं परुषितो मोहात् त्वयात्मवधकाङ्क्षिणा यदि निर्यातिता ते स्यात् सीता रामाय मैथिली नः स्याद्व्यसनं घोरम् इदं मूलहरं महत् वृत्तकामो भवेद्भ्राता रामो मित्रकुलं भवेत् वयं चाविधवाः सर्वाः सकामा न च शत्रवः त्वया पुनर्नृशंसेन सीतां संरुन्धता बलात् राक्षसा वयमात्मा च त्रयं तुल्यं निपातितम् न कामकारः कामं वा तव राक्षसपुङ्गवा दैवं चेष्टयते सर्वं हतं दैवेन हन्यते वानराणां विनाशोऽयं रक्षसाञ्च महाहवे तव चैव महाबाहो दैवयोगादुपागतः नैवार्थेन न कामेन विक्रमेण न चाज्ञया शक्या दैवगतिर्लोके निवर्तयितुमुद्यता विलेपुरेवं दीनास्ताः राक्षसाधिपयोषितः कुरल्य इव दुःखार्ताः बाष्पपर्याकुलेक्षणाः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 13शततमः सर्गः।